तस्य तद् sharing it. आरम्भं कुर्मः। सर्वे शृण्वन्ति इति चिन्तयामि। पठन्तु नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तु रूपं ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममूलहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नाम निवहानहं गायं कुहचन विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृतां मदीयक्लेशौघप्रशमनदशा नाम कियति न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिता भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयो भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीश स्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिः स्फीता भवतु मम सैव प्रशमयेदशेषक्लेशौघं न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनं नैगमवचो भवेन्मिथ्या रथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामगहृदि त्वदीयं त्वद्रूपं परमरसचिद्रूपमुदयात् उदञ्जद्रोमाञ्जो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडा
कीर्तिस्ते मा भूद्वरदगतभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां कंसदमना किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदयादहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि निवसान् यथा शक्तिव्यक्तं नतिनुति निषेवा विरचयन्। नमस्कारः। वयं सामान्यतया अहं चिन्तयामि 7 श्लोकान् पठितवन्तः इतः, इत्युक्ते तृतीयदशकतः अद्य 8 श्लोकः पठनीयः अस्ति। एतदेव गतसप्ताहे पठितवन्तः, विधूय क्लेशान् मे इति। इदानीम् अस्मिन् सप्ताहे वयं पठामः प्रभूताधिव्याधि प्रसभचलिते मामगहृति त्वदीयं तद्रूपं परमसुखचिद्रूपमुदयात् उदञ्जद्रोमाञ्जोगलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुरुपशमपीडापरिभवान्। पश्यतु कथं तस्य पठनं कुर्मः इति प्रथमं कारणं। श्लोकस्य पारायणं प्रथमं करणीयं किल। इदानीं यदा वयं बालिकायाः पारायणं शृणुमः तदा अर्थम् अपि वयं जानीमः इति कारणेन अहं चिन्तयामि तस्य पूर्ण आस्वादनं कथं भवति इत्युक्ते तदानीम् अस्माभिः वस्तुतया ध्यानं करणीयं, ध्यानावस्थायाम् अस्माभिः श्रोतव्यं। यदा 10 श्लोकान् वयं शृणुमः तत्र ध्यानावस्थायां तान् श्लोकान् वयं शृणुमः चेत् पठनस्य प्रथमसोपानमस्ति श्रवणं, तत्तु भवति एव श्रवणसमये। अनन्तरं द्वितीयसोपानमस्ति अस्माकम् अर्थ अवगमनम्, इत्युक्ते अर्थावगमनस्य सोपानानि अहं वदन्नस्मि इदानीम्। अर्थावगमनस्य इत्युक्ते अर्थ अवगमनं कथं भवति इति वयं चिन्तयामः चेत् तत्रापि भिन्नभिन्नसोपानानि 5 सोपानानि भवन्ति अर्थावगमने अपि। प्रथमं श्रवणसमये एकं प्रभूताधिव्याधिप्रसभचलिते मामकहृदि। पुनः पुनः वयं यदा शृणुमः इत्यस्य कः अर्थः? वयं वदामः तदपि एकरीत्या शृणुमः एव किल। श्रवणम् इति वदति चेत् वयं पारायणं कुर्मः, वयम् अन्य कस्यापि पाठनं शृणुमः अथवा श्लोकं शृणुमः, सर्वमपि श्रवणम् इति स्थाने आगच्छति। ततः मननं प्रति यदा गच्छति अर्थावगमनेन मीनिङ्ग् इति यद् वयं वदामः अस्माकं मातृभाषायाम् अथवा वयम् अवगच्छामः अन्तरङ्गं प्रति प्रवेशः भवति। तादृशी कापि भाषा भवति किल अस्माकं सर्वेषामपि। इत्युक्ते मातुः अङ्गे वयम् उपविश्य कया भाषया लालनं प्राप्तवन्तः तस्य एव नाम भवति, तस्याः भाषायाः नाम भवति मातृभाषा। तत्र मातृभाषा अस्माकं मातृराज्यम्, अस्माकं मातृसंस्कृतिः, संस्कृति, भाषा, देशः, भोजनं, वस्त्रम्, एतस्य सर्वस्यापि सम्बन्धः अस्ति।
एकं किञ्चित् भिन्नं भवति चेत् कथं भवति इत्युक्ते तस्य अन्तिम स्टेज् वयं चिन्तयामः चेत् इदानीं पश्यतु वयं मत्स्यं स्वीकृत्य भूमौ स्थापयामः चेत् जलात् मत्स्यं स्वीकृत्य भूमौ स्थापयामः चेत् तस्य जीवनं न भवति किल एवमेव अस्माकं जीवनस्य आधारः अस्माकं संस्कृतिः अस्ति चेत् इत्युक्ते संस्कृति आधारे वयं जीवनं कुर्मः चेत् धनस्य आधारे जीवनं कुर्मः चेत् भिन्नं केवलम् अर्थविषये मणिविषये चिन्तयति तद् भिन्नं किल अस्माकं पुरुषार्थचतुष्टयमस्ति धर्म अर्थ काम मोक्ष प्रथमम् अस्माकं चिन्तने किमस्ति धर्मः सर्वमपि धर्मस्य पञ्चाङ्के पञ्चाङ्कः इत्युक्ते बेस् तस्य अटिस्थानं धर्मः भवेत् अर्थसम्पादनमपि करणीयं काम अपि अनुभोक्तव्यं मोक्ष तु स्वातन्त्र्यं शान्तिः तद् स्वयमेव भविष्यति तत्र किमपि करणीयं नास्ति किन्तु तत् करणीयं चेत् कथमागच्छति तद् धर्मस्य अटिस्थानतत्त्वम् अस्माकं जीवने नास्ति चेत् अधर्ममार्गेण गच्छति तत् धनसम्पादनमपि कामापि सर्वमपि वयम् अनुभोक्तुं शक्नुमः तस्मात् किमर्थम् उक्तवान् इदानीम् अस्माकम् अवगमने मातृभाषायाः अथवा भारतस्य कापि मातृभाषा भवतु अथवा नारायणीयम् इति भगवद्गीता भागवतम् एतादृशानि पुस्तकानि अथवा एते ग्रन्थाः कया भाषया लिखितमस्ति संस्कृतेनैव लिखितमस्ति किल तत्र संस्कृतेन एव वयं पठामः तस्य अर्थ अवगमनार्थं केवलम् अस्माकं मीनिङ्ग् अवगमनार्थं मातृभाषायाः सहायं स्वीकुर्मः स्टेप् द्वयम् अभवत् एकं तु शृणोमि पुनः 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 यदा अहं शृणोमि नेत्रनिमीलनं कुर्वन् ध्यानावस्थायाम् एकाग्रतया अहं शृणोमि चेदेव मम आनन्दः भवति अथवा यत्र कुत्रापि प्रातःकाले अथवा सायङ्काले कदापि भवन्तः एकत्र स्वस्थतया शान्ततया उपविश्य पारायणं करोति चेदपि आनन्दः भवति अर्थं न अवगच्छामि चेदपि आनन्दः भवति तस्य अग्रिमसोपानमस्ति अर्थावगमनम् अपि भवति इति चिन्तयतु इतोपि मीनिङ्ग् अवगच्छामि इति चिन्तयतु इतोपि सन्तोषः भवति यदा मीनिङ्ग् अवगच्छति अर्थम् अवगच्छति श्लोकस्यापि कण्ठपाठः श्लोकः अपि कण्ठपाठः अस्ति अर्थस्यापि अवगमनं भवति तृतीयसोपानं प्रति वयं स्वाभाविकतया स्वयमेव गच्छति कदा यस्मिन् सन्दर्भे वयं वक्तुम् इच्छामः ध्यानं कर्तुम् इच्छामः भगवन्तं स्मर्तुम् इच्छामः तस्मिन् सन्दर्भे अस्माकम् अन्तरङ्गे सः श्लोकः आगच्छति तदा किं भवति शान्ततया अन्तरङ्गतः यदा वयं गायामः यदा अस्माकमेव स्वरेण वयं तत् शृणुमः अस्माकम् अन्तरङ्गे एव तस्य अर्थमपि स्पष्टं भवति तृतीय स्टेज् किमस्ति मननम् इति यदस्ति भावनां प्रति अस्मान् नयति किल अग्रे पश्यामि उदाहरणं वदामि अग्रे पश्यामि कः अर्थः अग्रे मम पुरतः पश्यामि अहं मम अग्रे पश्यामि अर्थः तावदेव अस्ति किल अहं द्रष्टुं शक्नोमि वयं सर्वे अवगतवन्तः किन्तु मननसन्दर्भे श्लोकस्य पूर्णार्थं वयं जानीमः
अग्रे पश्यामि तेजो निबिडधरगलायावलीलोभनीयम् इति यदा शृणुमः अग्रे कं पश्यामि, अग्रे किं पश्यामि, गुरुवायूर्पुरेशम् अग्रे पश्यामि इत्येव वदति. अग्रे पश्यामि इति वदति, अग्रे अहं पश्यामि इति अर्थबोधः न भवति. तत्र अर्थबोधः कः भवति? लक्ष्यार्थस्य बोधनं भवति. वाच्यार्थं गतं, तत्र लक्ष्यार्थं किमस्ति? अग्रे पश्यामि इति कथनेन कविः कां भावनां कृतवान्? यः शृणोति, यः पठति, यः पारायणं करोति, यः साधनां करोति, यः कोऽपि भवतु, यः भक्तः अस्ति, सः गुरुवायूर्मन्दिरस्य पुरतः स्थित्वा श्रीकोविल् यदा उद्घाटयति, गर्भगृहस्य उद्घाटनसन्दर्भे सः किं वदति? अग्रे पश्यामि तेजो इति वदति किल. तेजः कुत्र अस्ति? तेजः इदानीं ततोपि अग्रे गच्छति. मननसन्दर्भे किं भवति? मनसः स्तरं प्रति प्रथमम् इन्द्रियस्य स्तरे आसीत्, मम मुखे, मम श्रवणे कर्णेन्द्रियद्वारा अथवा मुखद्वारा नेत्रेन्द्रियद्वारा सर्वेषां साहाय्येन अहं पठन् आसम्. द्वितीयम् अर्थं यदा अवगतवान्, किञ्चित् किञ्चित् मम अन्तः प्रविष्टम्. अन्तः प्रविष्टम् इत्युक्ते मम मनसि प्रविष्टम्. अहं बहुधा वदामि, मलयाळभाषायाम् एकम् उत्तमपदमस्ति, मनसिल् आयि, इन् मैण्ड् इति अर्थः. मनसिल् आयि इत्युक्ते यत्किमपि केन् यु अण्डर्स्टाण्ड् इति पृच्छति किल. मलयाळभाषायां किं पृच्छति? मनसिल् आयो इति पृच्छति. उत्तरं किं? मनसिल् आयि. मनसिल् आयि इत्युक्ते एकः चषकः अस्ति, जलं स्थापयति, चषके जलं भवति चेत् वयं किं वदामः? जलं चषके अभवत्. तादृशं मम मनसि तद् भवति चेत् तदेव मननप्रक्रियां प्रति अस्माकं गमनस्य प्रथमसोपानमस्ति. पुनः भवान् यदा कदापि श्लोकं स्मरति, श्लोकं वदति, चाण्ट् करोति, इत्युक्ते श्लोकस्य कथनं भवति, पारायणं भवति, शृणोति, यत्किमपि भवतु, भवतः अन्तरङ्गे तस्य मननमपि तेन सह चलति. तदेव स्तोत्रकाव्यस्य सर्वस्यापि प्राधान्यं तत्र अस्ति. अनन्तरं यदा शृणुमः, यदा अर्थमपि अवगच्छामः, यदा भावनां प्रति अपि गच्छामः, अग्रिमसोपानमस्ति किम्? एकदृष्ट्या यदार्थ अवगमनम् इत्युक्ते तदेव एक्स्पीरियन्स् भवति श्लोकस्य. आङ्ग्लेयभाषायां तावदेव वक्तुं शक्नुमः, अनुभवः भवति, अनुभूतिः भवति. केवलम् अनुभवः न, अनुभूतिः भवति. सः श्लोकः, तस्य अर्थः, तत्र विद्यमानदेवः, अहम्, आवयोः मध्ये सायुज्यं भवति. तत्र कोऽपि भेदः नास्ति इति भवति. अप अहम् अनुभवामि, अग्रे पश्यामि इति यदा वदामि, अथवा यः कोऽपि श्लोकः प्रभूताधिव्याधिप्रसभचलिते मामकहृदि इति यदा वयं वदामः, अस्माकम् अनुभवः न भवति चेत् मेल्पतूर् लिखितवान्, मेल्पतूर् नारायणभट्टपादः लिखितवान् इति विचिन्त्य पठति चेत् विद्यालये श्लोकं पठामः किल, तादृशं भविष्यति. किन्तु आध्यात्मिकग्रन्थः इति किमर्थम् एतस्य नाम? स्वस्य अनुभूतिः भवेत् पठनसमये, स्वस्य अनुभवः भवेत् पठनसमये, स्वयम् एक्स्पीरियन्स् करणीयं श्लोकस्य प्रतिपदं, तस्य पदानां योजनं, तस्य अर्थः, तत्र विद्यमान अलङ्कारः, तद् एकरीत्या पठनं किल. अन्यरीत्या किमपि न जानाति, आहत्य तस्य एकः भावः, आहत्य तस्य एकः भावः, तस्य श्लोकस्य सम्पूर्णतया अहं पठामि चेत् ततः कं भावम् अहं स्वीकरोमि, सः भावः. तदेव सर्वदा वयं शृणुमः खलु, भावग्राही जनार्दनः. भगवान् किं स्वीकरोति एतत् श्रुत्वा?
अतः वयं भगवतः कृते यत्किमपि सर्वदा पूजायां वयं बहुविधनैवेद्यानि समर्पयामः. भगवान् किं स्वीकरोति, भगवान् ततः स्वीकृत्य खादति इति चिन्तयतु. अनन्तरं वयमपि चिन्तयामः किल किं समर्पयामः इति. तस्मात् भगवान् किं स्वीकरोति? प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा इति ततः एकैक अंशं मुद्रासहितं किल. यः अर्चकः अस्ति सः मुद्रासहितं भगवतः भगवत्सङ्कल्पः यः अस्ति तत्र सः प्रेषयति. तत्रापि सर्वमपि भावना एव. यदा भगवन्तं वयम् आवाहयामः तत्र किल, आवाहितो भव, सन्निरुद्धो भव, सान्निध्यं कुरु कुरु इति वदामः किल. तत्पूर्वं किं कुर्मः? अस्माकम् अन्तरङ्गात् एव भगवन्तम् आह्वयामः, भगवतः आवाहनं कुर्मः. वातावरणात् न भगवतः आह्वानम् अथवा आवाहनं. कुतः आवाहनं कर्तुं शक्नुमः? मम अन्तरङ्गात् यः मन्दिरे प्राणप्रतिष्ठां करोति सः तन्त्री अथवा तत्रत्य कोऽपि ऋषिः ते एव कुर्वन्ति किल. तादृशसामर्थ्यं ऋषीणां भवति. इदानीं पश्यतु, तमिळ्नाडुमध्ये पळनि इति बहु प्रसिद्धमन्दिरमस्ति. भोग ऋषिः तत्र प्रतिष्ठां कृतवान् इति कारणेन, अथवा मीनाक्षीमन्दिरं यत्किमपि मन्दिरं स्वीकरोतु, तत्र कः सम्भाषणं कः तत्र स्थापयति, तत्र किं भवति इत्युक्ते यः तत्र विग्रहम् अथवा किं वदामि भगवतः मूर्तिः तस्य स्थापनं करोति, तस्य एव तत्र चैतन्यम् इति भवति. तस्य अन्तरङ्गात् तत् स्वीकरोति. किमर्थम् उक्तवान्? वयम् एतं श्लोकं पठामः चेत्, वदामः चेत्, अर्थावगमनम् इत्युक्ते तस्य सोपानानि कानि? प्रथमं श्रवणम्, अनन्तरं मननं, निदिध्यासनम् इति वक्तुं बहु सरलमस्ति. तत् किम् इति अवगन्तव्यं किल. श्रवणं किम्? अहं शृणोमि इन्द्रियद्वारा अथवा नेत्रद्वारा अथवा मुखद्वारा, कर्णेन्द्रियद्वारा इत्युक्ते साक्षात् श्रवणम् इत्येव अर्थः, लिसनिङ्ग् किल. अनन्तरं हियरिङ्ग् तदपि अस्ति. तदेव लिसनिङ्ग् इत्युक्ते भिन्न अर्थः अस्ति किल. तत्र एव यदा कर्णद्वारा शृणोमि, नेत्रद्वारा पठामि, मुखद्वारा पारायणं करोमि, एतत् सर्वमपि श्रवणस्तरे तिष्ठति इति चिन्तयतु. किञ्चित् किञ्चित् तस्य मीनिङ्ग् विषये, अर्थविषये चिन्तनं कुर्मः. तदा तद् मनः अस्ति किल, तत्र किञ्चित् किञ्चित् गच्छति. इन्द्रियतः इन्द्रियराजा यः अस्ति तस्य समीपं प्रति वयं ट्रान्स्फर् कुर्मः किञ्चित्. किन्तु मनसि यदा भवति पूर्णतया अर्थम् अवगतवान्, किन्तु तत्र अनुभवः नास्ति, भावना नास्ति. अस्माकम् अन्तरङ्गे तस्य संस्थापनं कृत्वा तस्मिन् विषये सम्पूर्णभावनालोके अहं विहारं करोमि. एकविहङ्गः इव अहं डयनं करोमि तत्र किल. तदेव किमस्ति? तदेव वस्तुतया मननस्य पूर्णरूपमस्ति, अथवा तत्र भावनायाः लोकः. ततः अपि अग्रे गच्छामः चेत् किम्? अनुभवः अथवा अनुभूतिः इति. तत्र कोऽपि किमपि चलनं नास्ति, श्लोकं न वदामः, मनः अपि किमपि चिन्तने नास्ति. मनः इति यदासीत् तद् नष्टं भवति. तदा किञ्चित् विचारयुक्तस्थानं प्रति गच्छति, बुद्धि प्रति तद् गच्छति. बुद्धौ तद् संस्थाप्य यदा विचारं कुर्मः, ततोपि अग्रे एकमेव स्टेज् अस्ति. तत्र एव अहं तद् साक्षात् आनन्दं, शान्तिः, रसः इति अहम् अनुभवामि. अस्मिन् श्लोके अपि वदति, अस्मिन् दशके
बहुषु स्थानेषु एतस्य पदस्य उपयोगः भवति रसः इति कारणं किम् आनन्दः इति वदति चेत् न पर्याप्तं सन्तोषः इति वदति चेत् न पर्याप्तं शान्तिः इति वदति चेत् न पर्याप्तं साहित्यलोके रसः इति एकं पदमस्ति किल लिटरेचर् मध्ये संस्कृतसाहित्ये ध्वन्यालोके आनन्दवर्धन आचार्यः लिखति रसः इत्युक्ते रसो वै सः रसो वै सः इत्युक्ते कः अर्थः ब्रह्मानन्दः ब्रह्म एव रसः अन्यत् किमपि रसः नास्ति तस्य अनुभूति तस्य अनुभवः एकश्लोकस्य आनन्दः एकश्लोकस्य रसः एव तस्य आनन्दः किल यः कविः अस्ति सः एव अधिकरसम् अनुभवति वा अथवा यः भक्तः अस्ति सः एव अधिकरसम् अनुभवति वा काव्यस्य विषये कः जानाति समानमेव भवन्तः चिन्तयन्तु एकं सस्यस्य वर्धनं करोमि जलं स्थापयामि तत्र फलम् आगच्छति किल यः फलं खादति सः एव आनन्दम् अनुभवति सः एव रसास्वादनं करोति खलु सः यः वर्धितवान् सः एव करोति इति कोऽपि अर्थः नास्ति यः सस्यस्य आरोपणं कृतवान् सस्यार्थं जलसेचनं कृतवान् ते सर्वे आनन्दम् अनुभवन्ति किन्तु अत्यधिकम् आनन्दं कः भगवते वदति किल निगमकल्पतरोर्गलितं फलमित्येव वदति तत्र निगम इत्युक्ते किं शास्त्र अस्माकं शास्त्राणि किल सर्वं वेदाः उपनिषदः आगमाः शास्त्राणि सर्वं निगमाः एव निगमकल्पतरुः अस्ति इति चिन्तयतु तदेकं वृक्षः अस्ति इति चिन्तयतु तत्र एकं फलमभवत् तस्य फलस्य रसास्वादनं कः करोति ये रसं पिबन्ति तदा तत्र रसस्य भिन्नार्थः रसं पिबन्ति इत्युक्ते तस्य रसः तस्य सारः तस्य अंशः तत् पिबति समानमेव अस्ति श्लोकतः तस्य आनन्दं यः अनुभवति सः एव रसास्वादनं करोति इति अस्ति तादृशदृष्ट्या अस्माभिः द्रष्टव्यं अर्थावगमनम् इत्युक्ते इदानीं 5 स्टेज् मया उक्तं किल प्रथमं किमस्ति श्रवणं द्वितीयं किमस्ति मीनिङ्ग् पठनं तस्य वर्ड् टु वर्ड् मीनिङ्ग् किमस्ति इति वयं न जानीमः खलु तदर्थम् अनन्तरं तृतीयं किमस्ति तस्य मननस्य आरम्भे भावनाकरणं किल तदनन्तरं किञ्चित् तेन सह अनुभवः मनः अपि त्यक्त्वा बुद्धिं प्रति गच्छति विचारः तस्मिन् विषये यदा यदा तस्य आवश्यकता अस्ति तत्र तस्य विचारः अन्तिम अनुभवः किम् अस्ति सः श्लोकः अहं भगवान् अहम् आवयोः मध्ये कोऽपि भेदः नास्ति अहं तस्य आस्वादनं करोमि तस्मादेव एकां कवितां पठामः चेत् सर्वे समानरीत्या आस्वादनं कर्तुं न शक्नुवन्ति किल एकैकस्य अन्तरङ्गे कीदृशी परिशुद्धिः अस्ति तस्य मनः कियत् निष्कळङ्कः अस्ति सः तादृशम् आनन्दम् अनुभवति सः तादृशरसं ततः पिबति इत्यर्थः अस्माभिः एतादृशश्लोकानां पठने अथवा एतादृशग्रन्थानाम् अध्ययने तादृशरसानुभूतिः नास्ति चेत् एतस्य विपरीत अर्थमेव कदाचित् अवगच्छामः अत्र पश्यतु तदर्थमेव अहम् एतादृशविवरणं कृतवान् अत्र श्लोकस्य अर्थं पश्यामः चेत् कदाचित् अस्माकं मनसि भवति मेल्पतूर्नारायणभट्टपादः इति भक्तः अथवा महापण्डितः रोदनं करोति वा भगवतः पुरतः सः रोदनं करोति वा सः कष्टम् अनुभवति वा इति कदाचित् अस्माकं मनसि चिन्ता आगच्छति सः वदति किं वदति अन्यजनाः यदा भवतः विरुद्धं कार्यं कुर्वन्ति तादृशजनाः अपि मोक्षं प्राप्तवन्तः के हिरण्याक्षः हिरण्यकशिपुः कंसः तद् अग्रिमश्लोके कंसस्य नाम अपि सः सूचयति
एते सर्वे आनन्दम् इत्युक्ते ते किम् अनुभूतवन्तः? मोक्षं प्राप्तवन्तः किल? तस्मादेव पश्यतु कियत् सूक्ष्ममस्ति इति चिन्तयतु. प्रथमपदे एव प्रभूताधिव्याधि. आधिव्याधि इत्युक्ते कः अर्थः? तत्रैव चिन्तनं करणीयम्. आधि इत्युक्ते अस्माकं मनः सम्यक् नास्ति चेत् काम क्रोध लोभ मद मात्सर्यादिकारणेन अन्तरङ्गे यत् दुःखं भवति, कष्टं भवति, पीडा भवति, तस्य नाम एव आधि. व्याधि इत्युक्ते किं? रोगः. वयं पश्यामः मेल्पत्तूर् आधिकारणेन पीडाम् अनुभवति वा व्याधिकारणेन पीडाम् अनुभवति वा? व्याधि एव तस्य किल? तस्य रोगः एव. व्याधि कस्य भवति? शरीरस्य भवति. आधि कस्य भवति? मनसः भवति. आधि वा कष्टं व्याधि वा कष्टं? स्वयमेव चिन्तयन्तु. तदा वयं स्वयमेव अवगन्तुं शक्नुमः. कदाचित् वयं जनान् बहिस्तात् पश्यामः, ओ सुन्दरः अस्ति, उत्तम उद्योगः अस्ति, धनमस्ति, अमेरिकायाम् अस्ति, गृहमस्ति, बेङ्क् बेलेन्स् सम्यक् अस्ति, किन्तु वयं कदाचित् शृणुमः सः गत्वा आत्महत्यां कृतवान्, अथवा नित्यदुःखितः अस्ति, अथवा डिप्रेशन् अस्ति, सैकोलजिस्ट् समीपं वा सैकाट्रिस्ट् समीपं वा निरन्तरं गच्छन् अस्ति सः. किं कारणम्? अन्य कोऽपि रोगः नास्ति. शरीरस्य पीडायाः अपेक्षया शतगुणितं कष्टकरमस्ति मानसिकपीडा. मानसिकपीडायाः अपि अपेक्षया कष्टकरमस्ति का पीडा? बुद्धि. अस्माकं बुद्धिस्तरे पीडा भवति चेत् वयम् अवगन्तुमपि न शक्नुमः. पूर्वजन्म पापकारणेन तादृशम् आगच्छति इति वदन्ति. वयं तत् विषये अहम् अधिकं विस्तारं न करोमि, भवन्तः स्वयं चिन्तयन्तु. एतत्तु वयम् अवगन्तुं शक्नुमः. अहं चिन्तयामि मम किं वदामि, मम पादे वेदना अस्ति, शिरोवेदना अस्ति, अथवा दन्तवेदना अस्ति, अथवा अन्य केऽपि रोगाः सन्ति. ओ एतदेव लोके अत्यन्तं कष्टकरम् इति चिन्तयामि. किन्तु जीवने कदापि मानसिकपीडां वयम् अनुभवामः चेत् वयम् अवगन्तुं शक्नुमः तस्य समीपम् अर्बुदः अपि तस्य समीपं न गच्छति, केन्सर् अपि किल. वयं दृष्टवन्तः बहवः अस्माकम् आचार्याः अस्माकं दर्शने ते पीडायुक्ताः सन्ति किल. कस्यापि आचार्यस्य जीवनं स्वीकृत्य पश्यन्तु. कोऽपि रामकृष्णपरमहंसः, जनाः पश्यन्ति तस्य ओ कथं पीडाम् अनुभवति सः, किन्तु सः सर्वदापि अन्तरङ्गे आनन्दम् अनुभवन् आसीत्. कथं वदामि, भागवतं स्वीकृत्य पश्यन्तु. अस्माकं चिन्तने प्रह्लादः कष्टम् अनुभवति किल. प्रह्लादं कुत्र कुत्र स्थापितवान् सः? अग्नौ स्थापितवान्, पर्वतस्य उपरि नीत्वा ततः अधः पातितवान्. भिन्नरीत्या तस्य पीडां कृतवान्. किन्तु यदा यदा समयः मिलति सः नारायण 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 इति वदति. यत्र कुत्रापि भवतु, वातावरणं किमपि तस्य कृते नास्ति. पिता भवतु, पिता राक्षसः आसीत्, सः भवतु, गुरुकुले भवतु, मित्रैः सह भवतु, यत्र कुत्रापि यस्यां कस्यापि पीडायां तस्य मुखात् तस्य हृदयात् किम् आगच्छति? नारायण इति आगच्छति. सः सन्तोषं न अनुभवति चेत् कथम् आगच्छति तत्? किन्तु अत्र मेल्पत्तूर् वदति कंसादिजनाः, कंसः, हिरण्यकशिपु सर्वे अपि मोक्षं प्राप्तवन्तः. किन्तु तदर्थमेव एतत् पदम् अत्र स्थापितं. मरणपर्यन्तं तेषां कदापि जीवने समाधानमासीत् वा? रावणस्य जीवनं पश्यतु, हिरण्यकशिपोः जीवनं पश्यतु. अस्माकं भावनानुसृतं न,
भागवतं स्वीकृत्य पठतु, रामायणं स्वीकृत्य पठतु। तत्र कीदृश असमीचीनानि कार्याणि स्वस्य पुत्रस्य उपरि, स्वस्य पत्न्याः उपरि, स्वकुटुम्बस्य उपरि, स्वपितुः उपरि सर्वत्र ते कुर्वन्ति। कारणं किं? तेषां शान्तिः नास्ति, समाधानं नास्ति। तदेव व्याधि। व्याधि न आदि, आधिव्याधि इति वदति किल। तत्र किमर्थम् अहम् उक्तवान् इत्युक्ते, यदा भक्ताः भवन्ति अस्माकं चिन्तने ओ मेल्पत्तूर् नारायणभट्टपादः सर्वदा अपि तस्य किं वदामि वातरोगकारणेन पीडाम् अनुभवति, रोदनं करोति इति अस्माकं मनसि भवति। किन्तु मेल्पत्तूर् सदृशमहापण्डितः, तादृशः महाभक्तः, भगवन्तं साक्षात् दृष्टवान् अनुभूतवान् तादृशः, सः सामान्यजनानाम् अस्मत्सदृशजनानां स्तरे स्थित्वा एतस्य श्लोकस्य कथनं करोति, प्रार्थनां करोति। अस्मत्सदृशः सः। तत्र वयं कथं पृच्छामः भगवतः समीपम्, एवमपि प्रष्टुं शक्नुमः इति बोधयितुम् एषः श्लोकः अस्ति इति मम कथनस्य तात्पर्यं। पश्यतु, प्रभूताधिव्याधिप्रसभचलिते मामगहृति। किं भवति? प्रभूताधिव्याधिप्रसभचलिते प्रथमपदमस्ति। प्रभूताधिव्याधि पठनार्थमेव तत्र किं लिखितमस्ति? प्रभूत आधिव्याधिप्रसभचलिते। वस्तुतः एकं पदमेव अर्थकथनसमये, किन्तु अत्र अस्माकं पठनार्थमेव पृथक् पृथक् लिखित्वा रेखां स्थापितवन्तः सन्ति। प्रभूत आधि व्याधि प्रसभ चलिते। कः अर्थः? प्रभूतम् अनेकं यथेष्टं प्रभूतं वयं श्रुतवन्तः किल तत् पदं। प्रभूतं किम् अस्ति? आधि अपि अस्ति, व्याधि अपि अस्ति। मनसि अपि अत्यन्तं दुःखम् अस्माकं विषयः एव। प्रतिदिनं चिन्तयामः चेत् प्रातःकाले उत्थानानन्तरं कतिविध दुःखानि अस्मान् स्वीकर्तुं तिष्ठन्ति किल। जागरणसमयतः भिन्नभिन्नदूरवाण्याः आगच्छन्ति, वाट्सप् मध्ये आगच्छन्ति, अथवा किमपि नास्ति चेत् वयं गत्वा यूट्यूब् मध्ये दृष्ट्वा दुःखम् अनुभवामः। यत्र कुत्रापि गच्छता कालेन अनेक सोर्स् अस्ति। यत्र कुत्रापि स्वस्थतया 10 निमेषपर्यन्तम् उपवेष्टव्यम् इति चिन्ता एव नास्ति। प्रातः उत्थाय स्नानं कृत्वा स्वस्य श्वासस्य विषये भगवतः विषये चिन्तनं नास्ति चेत् मास्तु। यत्किमपि तत्र विचिन्त्य अर्धघण्टां यावत् उपविशति चेत् कीदृशी शान्तिः भवति किल। किन्तु न कुर्मः। वयं सर्वे अपि जानीमः एतत् कार्यं, किन्तु करोति वा न। कारणं किं? निष्ठा नास्ति, तत्र कृत्यता नास्ति। ततोपि अस्माकं त्वरा इच्छा कस्मिन् विषये अस्ति? कुत्रापि मम नाम किञ्चित् अग्रे आगच्छति वा, कुत्रापि 10 रूप्यकाणि अथवा $10 अधिकं मिलति वा, तद् चेत् किमपि करोति। श्वः भवतः उद्योगे एकवर्धनं भवति। श्वः आरभ्य 40 दिनानि अथवा 41 दिनानि भवान् प्रातःकाले 1 घण्टा एतत् कार्यं करोतु इति वदति चेत् वयं सर्वे अपि कुर्मः। तदानीम् अस्माकं निद्रा कुत्र गच्छति? आग्रहः, इच्छा मनसि भवति चेत् एतत् सर्वैः कर्तुं शक्यते, कर्तुं न शक्यते इति किमपि नास्ति। किन्तु तादृश स्वल्पकार्यार्थं वयमपि जानीमः तत् स्वल्पकार्यमेव, तत् मिलति चेत् सन्तोषः भवतु वा न, अनन्तरम् अन्यत् किमपि मिलति वा इति पश्यामः। तत्र वयं सर्वे अपि समयस्य व्ययं कर्तुं शक्नुमः। तत्र वदति प्रभूतम् आधिव्याधि अस्ति, प्रसभचलिते। अग्रिमपदं किमस्ति? प्रसभचलिते। प्रभूताधिव्याधिप्रसभचलिते किमस्ति? प्रसभचलिते चलनं भवति। तत्र आधिव्याधिकारणेन कुत्रापि बहु चलनं भवति। आधिव्याधिकारणेनैव कस्य चलनं भवति? हृदयस्य चलनं भवति। मनसः अथवा हृदयस्य, आध्यात्मिकरीत्या हृदयम् इति वदति चेत् किम् अस्ति?
हृ इति अस्माकं हृ इति हृदयस्य अन्धकारे एव हृदयस्य हृदयगुहायामेव अङ्गुष्ठमात्र पुरुषः तिष्ठति इत्युक्ते आत्मा अस्माकं जीवः इति यद् वदति तत् अस्ति। यद् अहं पूर्वमपि उक्तवान् यद् रक्तं किं वदामि सर्वत्र ददाति यदा पम्प् करोति तत् हृदयस्य विषये न वदति अत्र। तदर्थमेव भावना आवश्यकी। अस्माकं हृदयः तत्र एव किं किम् आगच्छति? करुणा, दया, प्रीति, प्रेम किल एतादृश बहुविधगुणाः सन्ति। तत्सर्वं कुत्र आगच्छति? हृदये। तस्मिन् स्थाने तस्य चलनं भवति। कारणं किम्? आधिव्याधिकारणेन प्रभूताधिव्याधिप्रसभचलिते मामगहृदि अनन्तरं मामगहृदि मम हृदये करेक्ट् उक्तमस्ति। मम हृदये परमरसचिद्रूप पूर्ण परमरस अहम् उक्तवान् किल रस इति पदमेव अत्र सर्वत्र बहुषु श्लोकेषु पश्यतु आनन्दः इति सः उपयोगं न करोति। बहुत्र परमात्मा इति वक्तव्यं, पूर्णम् इति वक्तव्यं चेत् रस इति आनयति सः। परमरस चिद्रूपं तदेव रूपं मामगहृदि मम हृदये परमानन्दस्य परमशान्तिः तस्य रूपं यदस्ति तदहं न अनुभवामि। कारणं किम्? अहं न पश्यामि, नेत्रेण न पश्यामि, न अनुभवामि, अहं तस्य एक्स्पीरियन्स् न करोमि। वयं बहुवारम् उदाहरणानि श्रुतवन्तः किल। एक जलाशये तस्य अधः जलाशयस्य अधः एकरत्नम् अस्ति चेत् रत्नं वयं द्रष्टुं न शक्नुमः। कारणं किं? जलं बहु चलति चेत्। जलाशयस्य जले चाञ्चल्यमस्ति चेत् चलति चेत् हृदयम् इति यत्र अस्ति तत्र आधिव्याधिकारणेन मानसिकशारीरिकपीडाकारणेन बहु चलनमस्ति इति कारणेन हे शम्भो अहं कदापि शान्तिं न अनुभवामि इत्यर्थः। मामगहृदि परमरसचिद्रूपं न मिलति। कारणं किं? त्वदीयं भवतः तत् रूपं सर्वम् अवगच्छन्ति किल। त्वदीयं भवतः तत् तत् इत्युक्ते दिव्यं तत् इति सर्वदा वदति, सः इति वदति। रसो वै सः इति वयम् उक्तवन्तः। रसः इत्युक्ते सः एव। तत् एतत् न तत् इत्युक्ते परब्रह्मरूपं परमानन्दरूपम् आत्म आनन्दं परमशान्तिः तत् किं भवति? त्वदीयं तद्रूपम् उदीयाद् भवतः रूपम् उदयात् इत्युक्ते उदयः भवतु इति प्रार्थना एव। इदानीम् उदयति वा? न उदयति। कारणं किं? तस्य कारणं प्रभूताधिव्याधि। तेन कारणेन किं? हृदयस्य चलनमस्ति इति कारणेन भवतः रूपं तत्र उदयः न भवति इति भगवान् मेल्पत्तूर् न वदति। उदयः भवतु इति तत्र हृदयकुहरे हृदये भवतः रूपं तद्रूपम् उदयात्। उदयः भवति चेत् किं भवति? अहं जानामि तद् उदञ्जद्रोमाञ्ज। उदयः भवति चेत् तस्य लक्षणं भक्तः भक्तिः तस्मिन् अस्ति चेत् तद् लक्षणमेव अत्र ददाति। किं भवति? उदञ्जरोमाञ्ज। रोमाः सन्ति किल अस्माकं शरीरे, तत्सर्वं तिष्ठन्ति। रोमाञ्चः भवति, रोमाञ्चकञ्चुकितः भवति इति वदति। अनन्तरं गलितबहुहर्षाश्रुनिवहः। अश्रुः काश्रु दुःखेन अश्रु न हर्षाश्रु
हर्षाश्रु इत्युक्ते सन्तोषेण नेत्रतः अश्रुप्रवाहः रोमाञ्चः तस्य निवहः इत्युक्ते तस्य समूहः सम्पूर्णं निवहः दुरुपशमपीडा परिभवन् तदा दुरुपमशम कष्टमस्ति पीडा परिभवन् एतादृश्यः पीडाः आधिव्याधि सन्ति किल मम भिन्न आधिव्याधिः तत् कारणेन यथा विस्मर्यासं किमभवत् तेन कारणेन दुरुपशमपीडा परिभवन् इति कारणेन विस्मर्यासन् अहं सर्वमपि विस्मरामि किं विस्मरामि मम अन्तरङ्गे एव एषः आनन्दः अस्ति इति अहं विस्मरामि इति अर्थः मम हृदयकुहरे एव मम हृदयम् इत्यस्य अहम् उक्तवान् हृदयम् इत्युक्ते वयं यदा कदापि ध्यानं कुर्मः चेत् भगवन्तं वयं कुत्र कल्पयामः अस्माकं हृदये किल हृदये किं कस्य वयं चिन्तनं कुर्मः एकश्वेतवर्णस्य पङ्कजं कुतः आगच्छति पङ्कात् जायते इति कारणेन पङ्कजं मालिन्यादेव तस्य जन्म किन्तु पङ्कजे पङ्कस्य स्पर्शः भवति वा न तस्मादेव तत्र हृदयं यदा शुद्धं भवति वयम् अस्मिन् संसारलोके एव जीवनं कुर्मः किन्तु मम हृदये मम पङ्कजे मम पद्मे किल मम हृदयकमलस्य विकासः यदा भवति तत्र सरस्वती उपवेष्टव्या वा अन्य कापि उपवेष्टव्या वा इति केन निश्चयः करणीयः मया एव निश्चयः करणीयः मम हृदयपद्मस्य शुद्धिः अस्ति चेत् तदेव शुभ्रवर्णस्य कमलम् इति वदति तत्रैव का आगत्य उपविशति सरस्वती उपविशति सरस्वती इत्युक्ते का विद्यायाः देवता तत्रैव किं भवति वीणा वादनं भवति जपमाला भवति हस्ते पुस्तकं भवति किं किम् अस्ति ज्ञानं तस्य आस्वादनं तस्य लयः एतत् त्रयमपि तत्र सरस्वत्याः बुद्ध्या एतत् सर्वं प्राप्तव्यमस्ति तस्मादेव सरस्वती इति वदति एतत् कदा भवितव्यं जन्म इति यदा भवति एतस्य प्राप्तिः एव तस्मादेव कस्य पुत्री इत्यपि वदति पत्नी इत्यपि वदति कस्य नाम ब्रह्मदेवस्य सृष्टिकर्ता ब्रह्मदेवः तस्य पुत्री वा भवतु पत्नी वा भवतु इत्युक्ते तस्य तावत् समीपे अस्ति का ब्रह्मणः तावत् समीपे अस्ति सरस्वती बुद्धि ज्ञानं तत्र गन्तुं कः मार्गः हृदयविशुद्धिः हृदयविशुद्धिः इत्युक्ते किं मनःशुद्धिः मनः शुद्धं करणीयं मनःशुद्धं कर्तुं किम् अस्ति कः मार्गः आधिव्याधिप्रशमनं करणीयम् आधिव्याधि इत्युक्ते किं शरीरस्य इन्द्रियाणां रोगपीडाः किल एतत् कथं गच्छति श्लोकपठनेनापि गच्छति श्लोकस्य अर्थचिन्तनेनापि गच्छति श्लोकस्य भावनां करोति चेदपि गच्छति किल श्लोकम् अनुभवति चेदपि गच्छति तस्य भावनां कुर्वन् भवान् अनुभूतिं प्राप्य तस्मिन् यदा भवान् लयं प्राप्नोति तस्मिन् सन्दर्भे भवान् सर्वविध अनुग्रहमपि प्राप्नोति इति वदति तदेव मेल्पत्तूर् एतादृशश्लोकैः अस्मान् पाठयति साक्षात् केवलं वेर्ड् टु वेर्ड् मीनिङ्ग् स्वीकृत्य गच्छामः चेत् पाण्डित्यप्रकटनार्थं वयं तत्र अर्थकथनं कुर्मः चेत् वयं दृष्टवन्तः किल बहवः जनाः नारायणीयं वा भवतु भागवतं वा भवतु सम्पूर्णभागवतं पठित्वा किं पठितवान् मातुलं मारयितुं शक्यते इति पठितवान् कारणं किं भगवान् तदेव कृतवान् किल कंसं मारितवान् तस्मात्
मातुलं मारयितुं शक्यते इति पठितवान् रामायणं पठित्वा किं पठितवान् पत्न्याः उपेक्षां कर्तुं शक्नोति इति पठितवान् चेत् कः अर्थः रामस्य अयनं तदा सीतायाः अपि अयनमस्ति रामायणं रमायाः अयनं रामायणं रमा का सीता एव तत्र सीतायाः यात्रा यत्र समापयति तत्र रामायणमपि समापयति अनन्तरं किं भवति उत्तररामायणम् इति भवति तदनन्तरं तादृशमेव अस्माभिः ततः कः अर्थः गृहीतव्यः अस्माकं दर्शनं कथं भवेत् वयं रक्तवर्णस्य उपनेत्रं स्थापयित्वा पश्यामः चेत् रक्तवर्णेन एव सर्वमपि पश्यामः किल अस्माकं ततः भिन्नभिन्न अनावश्यकस्थानेषु वादविदण्डवादं कर्तुं कार्याणि आवश्यकानि इत्येव भवान् पश्यति मम पाण्डित्यप्रकटनस्य आवश्यकता अस्ति इति रीत्या पश्यति तत् भवान् प्राप्नोति अथवा हृदयस्य विशालतायाः कृते हृदयशुद्धीकरणाय आधिव्याधिप्रशमनार्थं वयं प्रह्लादस्य कथां पठामः चेत् प्रह्लादः किम् अनुभूतवान् तत् प्राप्तुं शक्नुमः नो चेत् हिरण्यकशिपुः किम् अनुभूतवान् तत् प्राप्नोति किल हिरण्यकशिपुः राज्यं प्राप्तवान् धनं प्राप्तवान् यद्यद् भौतिकं वयम् इदानीं चिन्तयामः तत् सर्वं प्राप्तवान् किन्तु किं न प्राप्तवान् मनश्शान्तिः सन्तोषः आनन्दः रसः तद् न प्राप्तवान् तस्य जीवनं स्वीकृत्य पठतु तदानीम् अवगन्तुं शक्नुमः किन्तु प्रह्लादः तद् प्राप्तवान् कस्यापि विषये चिन्तयतु बलिः महाबलिः किल असुरकुले जन्म प्राप्तवन्तः एते सर्वे असुरकुले जन्म प्राप्तवन्तः तदापि ते एतदेव प्राप्तवन्तः के महाबलिः भवतु अथवा प्रह्लादः भवतु यः कोऽपि भक्तः भवतु तदेव मेल्पत्तूर् अत्र यद् वदति तद् अस्माकं कृते सामान्यजनानां कृते सः वदति एवमपि वयं वक्तुं शक्नुमः आदिव्याधि इति शक्नुमः किन्तु आदिव्याधि इति अस्ति इति कारणेन रोदनं कुर्वन् नास्ति सः तस्य अन्तरङ्गे अनुभूतितलं प्रति यदा वयं गच्छामः तत्र वयं शान्ततया आनन्देन सन्तोषेण वैराग्यं सम्पादनं यदा कुर्मः तत्र एव शान्तिः अस्ति इति अस्मान् सम्यक् एतादृशश्लोकेन सः बोधयति इति चिन्तनम् इदानीं पश्यतु श्लोकस्य पठनं कथं प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्जद्रोमाञ्जो गलितबहुहर्षाश्रुनिवहो यथा विस्मर्यासं दुर्वशमपीडापरिभवन् तत्र तस्य पदच्छेदं वयं दृष्टवन्तः प्रभूताधिव्याधि प्रसभजलिते अनन्तरं मामकहृदि त्वदीयं तद्रूपं परमसुखचिद्रूपम् उदीयात् उदञ्जद्रोमाञ्चः गलितबहुहर्ष अश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडापरिभवन् इति पदच्छेदः अनन्तरं पदपदार्थः इदानीं सर्वं मया उक्तम् अहं चिन्तयामि भवन्तः अवगतवन्तः इति प्रभूत आधिव्याधिप्रसभचलिते इत्युक्ते सदा सर्वदा पीडया भावितः शारीरिकस्तरे मानसिकस्तरे च शारीरिकस्तरे एव व्याधि आधि कुत्र भवति मानसिकस्तरे भवति तद् सम्यक् मननं करोतु सम्यक् अवगच्छति किं गभीरमस्ति इत्यपि अवगच्छति मामकहृदि मम मनसि मम अन्तरङ्गे मम हृदये त्वदीयं तद्रूपं परम
सुखचित् रूपं तव रूपं यत् च अद्वैतपरमानन्दस्वरूपं रसात्मकं रूपं भवतः उदीयात् तद् आगच्छेत् उदीयात् इत्युक्ते तत्र अस्ति इदानीं सूर्यस्य उदयः भवति सूर्यः तत्र नास्ति वा सूर्यः पूर्वमेव तत्र अस्ति किन्तु वयं सूर्यं कदा पश्यामः वयं कदा अनुभवामः तदा वयं वदामः सूर्यस्य उदयः एवमेव अस्माकम् अन्तरङ्गे अपि तत्र अस्ति उदीयात् प्रकाशः ततः आगच्छेत् ज्ञानं ततः आगच्छेत् तद् कदा आगच्छति तत्र यदा आगच्छति तदा किं भवति उदञ्जद्रोमाञ्चः तत् परमानन्दस्वरूपदर्शनेन मनसि आनन्दरोमाञ्चः भवतु गलितबहुहर्षाश्रुनिवहः तव स्वरूपदर्शनेन आनन्द अश्रूणां सततप्रवाहः भवतु सततं सर्वदा नेत्रतः अश्रूणि यथा एवं प्रवाहः भवति मनः अन्तरङ्गः सर्वमपि आर्द्रं भूत्वा सर्वमपि तत्र लयं यदा प्राप्नोति तदानीम् आनन्दः एव अवशिष्यते तत्र मनः इति एककार्यमेव न भविष्यति तदेव यथा विस्मर्यासं तेन च सर्वं विस्मृतं भवतु तदानीं लोकस्य एव विस्मृतिः भवति समाधि मध्ये समाधि अवस्थायां वयं भवितुं शक्नुमः दुरुपशमपीडा परिभवन् लोके विद्यमान लौकिक रोगादिजनितपीडाः तत्सर्वं भवान् मम जीवनात् दूरं नयतु भगवान् इति अस्ति तस्य अर्थः सामान्य अर्थः हे गुरुपवनपुरेश मम मनः सदा लौकिकरोगादिपीडया बद्धः अस्ति तत्र कृपया भवतः कृपया अन्य कोऽपि मार्गः नास्ति एकः एव मार्गः कृपा तदर्थं किं कृपा करणीयं चेत् कृपाते सिन्धो इति अस्ति किल बहु स्थानेषु प्रार्थनां करोति कृपा यदा भवति भगवद्गीतायां वयं दृष्टवन्तः द्वितीयाध्यायस्य आरम्भदशायां दशमश्लोके वा तत्र कुत्रापि यदा अर्जुनः तस्य भगवन्तं करुणया यदा दृष्टवान् वत्सः धेनुं यदा पश्यति तादृशं यदा दृष्टवान् तदा एव नेत्रतः किम् आगतं तस्य अर्जुनस्य नेत्रतः अश्रुधारा यदा भवति कृपा तदा भगवतः समीपतः आगतं तदा एकेन कारणेन तत्र कृपया तव परमानन्द अद्वैतरूपम् उदितं भवतु इति अर्थः तदा एव तव दर्शनेन अहं परमानन्दम् अनुभवामि तस्य च रोमाञ्चः सर्वविधं शारीरिकं मानसिकं च दुःखं निवारयति इति सामान्य तस्य लिटररी मीनिङ्ग् अस्ति सामान्य अर्थः एतावदेव अत्र एतस्य श्लोकस्य विषये अद्य वयं चिन्तनं कुर्मः वयम् इदानीं शान्तिमन्त्रम् उक्त्वा समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः कृपया सर्वेषां दूरवाणी